दुर्गा सप्तशती पाठ प्रारम्भे नमस्कार मन्त्र नमो देव्यै महादेव्यै शिवाय सततं नमः। नमः प्रकृत्ये भद्राय नियता प्रणतास्मताम्। मन्त्रशुद्धिमन्त्र ॐ आत्मतत्त्वं शुद्ध्यामि नमः स्वाहा। ॐ ह्रीं विद्यातत्त्वं शुद्ध्यामि नमः स्वाहा। ॐ क्रीं शिवतत्त्वं शुद्ध्यामि नमः स्वाहा। ॐ ऐं क्लीं सर्वतत्त्वं शुद्ध्यामि नमः स्वाहा। ॐ संकल्पमन्त्र ॐ विष्णुर्विष्णुर्विष्णुर् ॐ नमः परमात्मने। श्रीपुराणपुरुषोत्तमस्य श्रीविष्णोराज्ञया पर्वतान्तरस्थाय श्रीदुर्गाय द्वितीयपरार्धे श्वेतवरे कलियुगे द्वितीयपादे जम्बूद्वीपे भारतवर्षे भारतखण्डे आयवतार हिमालय दक्षिणेषु पुण्यप्रदेशे भारद्वाजगोत्रे वर्तमानस्य चतुर्युगस्य 28तमे कलियुगे प्रथमे चरणे महायुगमध्यगताया उत्तमे शुभतिथौ शुभयोगे शुभनक्षत्रे शुभकरणे शुभलघुकर्णे एवं गुणविशेषणविचित्तायां शुभपुण्यतिथौ सकलशास्त्र श्रुतिस्मृतिपुराणोक्तफलप्रदाया अनुकूलताया अनुकूले स्थले अनुकूल गोत्रे अनुकूले नाम्बरे सुपुत्र संपन्नाया श्रीमद्रग्वगुणाति प्रभूतगणधानयुक्ताय विनयशिलाय पण्डिताय धर्मपत्नी समेतस्य श्रीमत्प्रज्ञालिने सर्वाभीष्टफलसिद्ध्यर्थं तदाज्ञया श्रीदुर्गा सप्तशती पारायणं करिष्ये। कर्मणां साक्षिवत्तिष्णुवर प्रीतो भातु श्रीमान् महालक्ष्मी महामाया देवी स्मृत तत्तत्फलसिद्ध्यर्थं शास्त्ररहितं सप्तशती पारायणं करिष्ये। ॐ ऐं क्लीं चामुण्डाय विच्चे। इस मंत्र का जप 3 बार करें। ए शपथ संकल्प हेतु शापोद्धार मंत्र। ओम ह्रीं क्लीं श्रीं क्लीं चंडिकाये दशाक्षरायुष्मान कुरु कुरु स्वाहा। यो यासे पाठ पूर्व रक्षा हेतु बीज मंत्र। ॐ ह्रीं श्रीं सप्तशती चंडिके उल्लंघ्य कुरु कुरु स्वाहा। ॐ मूलमन्त्र जीनि स्तुति मंत्र। ॐ ह्रीं ह्रीं हे ऐं मूलमन्त्र जीनि विद्ये त्रैलोक्यपालायिताय श्रीं ह्रीं ऐं स्वाहा। ॐ मार्कण्डेय ऋषिदारं प्रतिपादितमन्त्रशुद्धि एवं संरक्षण हेतु। ॐ ह्रीं ह्रीं हे ऐं चें महाशर्यपन्नमजकुरन्धको ओ रद्रयामरतन्तमे वरमतने नालकमनतवंशिने विञ्चङ्गाये नज प्रसिद्धियज्ञनाशाय विरोचनाय नमः। वसिष्ठनारकसन्दत्वाजमन्त्रविद्वित प्राण्निरर्षि सर्वभूमयानुमात। श्रीमती धाता चण्डिकायै नमस्तुभ्यं। हिरुणात्मश्नुरूपुर्दासविशुतिर्विमोचनं सङ्कल्पिकताडसिद्धिं।